दिशां पतिं नमस्यामि सर्व कामफलप्रदां कुर्वन्तु सकलं कर्म कुर्वन्तु सततं शुभं दिशां पतिं नमस्यामि सर्व कामफलप्रदां कुर्वन्तु सकलं कर्म आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति एवं वेद आयतनवान् भवति असैकपन्नवामायतनम् योमस्य दवदायतनं वेद आभो वा अमुष्यदवदायतनम् एवं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति योपामायतनं वेद नक्षत्राणि वा अपामायतनम् यो नक्षत्राणामायतनं वेद आभो वै नक्षत्राणामायतनम् एवं वेद भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनं वेद संवत्सरो संवत्सरस्यायतनं वेद आभो वै संवत्सरस्यायतनम् एवं वेद प्रत्येव तिष्ठति नमो वयं वै श्रवणाय कुर्महे कामेश्वरो वै श्रवणो ददातु महाराजाय नमः एककृष्णेन शतबाहुरा ये हरमे वामय्यन्मया दुष्कृतं कृतं मृत्युये ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता मृत्तिके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितम् मृत्तिके प्रतिष्ठिते सर्वं तन्मे निर्मृतमृत्तिके तया हतेन पापेन गच्छामि परमां गतिम् नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः विश्वक्सेनाय विद्महे वेत्रहस्ताय धीमहि तन्नः प्रचोदयात् గోవిందా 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 గోవిందా